कल्याण जगन्नाथ। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। विश्वदा रामेण धाना गर्भं स्वामवार्माते यज्ञपतिवासीता वसो पवित्रामसि शतधारं वसो पवित्रामसि सहस्राधारं देवस्वा स्वभीतामध्वानकतोषि पिप्पोलाजसो सावेङ्गः देवं मकरेण सायतरं देवासो आजो सन्ता विश्वे हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। वक्रस्य कनेन काशे चक्कसाभीता पुनः तच्छिद्रेण कल्प्रेण सोऽयस्य रश्मिभिः तस्याते पवित्रपूतस्य अर्थापुने अच्छकेयम् आवो देवास एमय बाणं प्रायत्यद्धरे आवो देवास आशिषो यज्ञं सभामये सहा यज्ञमनसो रन्तरिक्षा